नमस्कारः, स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ताप्रसारणे। अहमस्मि ऋषिराजपाठकः। सम्प्रति अद्यतनवार्ताः। विगतशनिवासरे दुरापन्नस्य भूकम्पस्यानन्तरं नेपालं समाह्वानं सम्मुखीकरोति। भूकम्पेन मृतकानां संख्या भूयोऽपि 10,000 भवितुं शक्नोति इति प्रशासनेन आशंका प्रकटितास्ति। ऋतोः प्रातिकूल्यकारणात् साहाय्योद्धारकार्यं बाध्यते। तत्र भूयोऽपि वृष्टेः प्रबलवात्याः विद्युन्निपातस्य च आशंका प्रकटितास्ति। भूकम्पदुष्प्रभावितेषु 60 जनपदेषु नेपालप्रशासनेन 9 जनपदानि भृशं प्रपीडितक्षेत्रत्वेन उद्घोषितानि सन्ति। भूकम्पे मृतकानां प्रति संवेदनां प्रकटयितुं नेपालप्रशासनेन स्वीयराष्ट्रियध्वजं मंगलवासरात् बृहस्पतिवासरं यावत् अर्धावनतं विधातुं निर्णीतमस्ति। नेपाले साहाय्योद्धार कार्यार्थं भारतेन NDRF इति राष्ट्रियापत् साहाय्य बलस्य भूयोऽपि 6 वृन्दानि प्रेषितानि सन्ति। अनेन सहैव भूकंप पीडितेषु क्षेत्रेषु प्रेषितानां राष्ट्रियापत् साहाय्य बलस्य वृन्दानां संख्या संकलय्य 16 मिता संजाता अस्ति। विगतेषु कतिपयेषु दिवसेषु 6 वृन्दानि साहाय्योद्धार कार्येषु संलग्नानि सन्ति। साहाय्योद्धार कार्येषु साहाय्य प्रदानार्थं भारतीय नौसेनायाः 16 सदस्य आत्मकं चिकित्सकीय वृन्दमेकं नेपालं संप्राप्स्यति इति संभाव्यते। वृन्देस्मिन् 6 चिकित्सकाः 10 सहायकाश्च वर्तन्ते। अत्रांतरे नेपालाय रक्सौल मार्गेण निष्क्रमणार्थं भूयोऽपि बसयानानि प्रचालितानि। बिहारे च स्थितिः सामान्या वर्तते। प्रतिवेशिदेशान् प्रति साहाय्यविषयिणीं वचनबद्धतां पौनःपुन्येन व्याहरन् प्रधानमन्त्री श्रीनरेन्द्रमोदी न्यगादीत् यत् अस्मिन् संकटकाले नेपालं एकाकी नास्ति। भारतं नेपालस्य सर्वसम्भवसाहाय्यं विधास्यति। स्वीय आधिकारिकयात्रायां समुपागतः अफगान राष्ट्राध्यक्षः अशरफ गनी नेपाले विधीयमानानां साहाय्यत्राणचेष्टानां विषये प्रधानमन्त्रिणः श्रीमोदिनः नेतृत्वं प्रशंसितवान्। अफगानिस्ताने हिंसापाकरणं समेत्य पुनर्निर्माणार्थं रचनात्मक कार्याचरणाय भारत अफगानिस्तान देशाभ्यां गतदिने प्रबला समीहा प्रकटिता। प्रधानमन्त्रिणः नरेन्द्रमोदिनः भारतयात्रार्थं समागतस्य अफगानिस्तान राष्ट्राध्यक्षस्य अशरफ गनी महोदयस्य च मध्ये उभयोः देशयोः सुरक्षा सम्पर्क प्रभृतीन् विषयान् समेत्य विभिन्नेषु प्रमुखेषु विषयेषु परिचर्चा सञ्जाता। देशद्वयमध्ये व्यापार विवर्धनार्थं च सम्पर्क संवर्धनस्य आवश्यकता सबलं प्रतिपादिता। कांग्रेस उपाध्यक्षो राहुल गांधी पंजाबे भूम्यधिग्रहण विधेयकं विरुध्य अभियोद्धुं प्रयतते। राष्ट्रीय लोकतांत्रिक संयुति प्रशासिते राज्ये रेलमाध्यमेन यात्रां विधाय असौ कृषकाणां स्थितिम् अन्वीक्षितुं तान् अमिलत्। कृषकैः सह मेलनानन्तरं असौ अंगीकृतवान् यत् कृषकसम्बद्धमेतद् भूम्यधिग्रहण विधेयकम् एकं राजनैतिकम् अभियानं वर्तते। मध्यप्रदेशे व्यापम प्रवञ्चना प्रकरणे मुख्यमन्त्रिणं शिवराज सिंह चौहानं विरुध्य षड्यंत्र विरचनार्थं भाजपादलेन कांग्रेस दलं अधिक्षिप्तम्। अथ च विषयेस्मिन् कांग्रेस अध्यक्षया सोनिया गांधिना क्षमा याचनार्थं अध्यर्थितम्। नवदिल्ल्यां भाजपा संसदीय दलस्योपवेशनानन्तरं केन्द्रीय मन्त्री रविशंकर प्रसाद अब्रवीत् यत् विषयेस्मिन् विशिष्टान्वीक्षण वृन्दस्य अन्वीक्षणं जबलपुर उच्च न्यायालयेन पर्यवेक्षितम्। अपि च प्रवञ्चना प्रकरणेस्मिन् मुख्यमन्त्रिणः तस्य परिवारस्य च संलिप्तिः आधारहीना प्राप्ता। शासनाधिरूढेन तृणमूल कांग्रेस दलेन पश्चिम बंगाले नगरपालिका निर्वाचनेषु 92 स्थानेषु 70 स्थानानि विजितानि। वामसंयुतिः कांग्रेस चेति विपक्षिदलाभ्याम् आहत्य 5 एव स्थानानि अधिगतानि। तृणमूल कांग्रेस दलेन च कोलकातानगर निगमे 44.5 स्थानेषु 14.5 स्थानानि विजित्य प्रशस्तं बहुमतम् अवाप्तम्। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ताप्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत्तावत् शुभं मङ्गलम्।